नमस्ते। अद्य राष्ट्रीय युवा दिवस अस्ति। अस्मिन् दिवसे एव त्रिषष्ट्युत्तर अष्टादशतमे वर्षे स्वामी विवेकानन्दस्य जन्म अभवत्। तं महात्मनं मम शतं शतं प्रणामः। भारतीय युवकानां आयुषेषु स्वामी विवेकानन्दस्य सर्वाधिक प्रभावः अस्ति। अद्य अपि सः युवकानां कृते आदर्शः अस्ति। यदि वयं स्वामी विवेकानन्दस्य आदर्शनाम अनुसरणं कुर्मः तर्हि अस्माकं जीवनं नैव पराजयं भविष्यति। हरिओम नमस्ते। तस्य जीवनस्य नैके प्रसंगाः आधुनिक युगे अपि प्रेरणादायी सन्ति। सः एव पाश्चात्य देशेषु भारतस्य तत्त्वज्ञानस्य परिचयम् अस्ति। सः खलु आदर्शः भारतीयः युवकः। हरिओम। तस्य आयुष्यं भारतीय तत्त्वज्ञानस्य धर्मस्य तथा च ज्ञानस्य विज्ञानस्य श्रेष्ठम् उदाहरणमस्ति। एतदेव कारणमस्ति यत् तस्य जन्मदिवसः अस्माकं राष्ट्रस्य युवादिवसः अस्ति।